इदं नमः। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। ॐ भूर्भुवः स्वः क्लीं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। क्लीं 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 ॐ स्वाहा। इदं महाशक्त्यै इदं नमः। ॐ ऐं ह्रीं श्रीं क्लीं चामुण्डायै विद्महे स्वाहा। इदं चामुण्डायै इदं नमः। सावित्री मंत्राहुतिः। ॐ भूर्भुवः स्वः महाजनः तपः सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं सावित्री इदं नमः।